श्रीमद् वाल्मीकि रामायणं युद्धकाण्डं नवनवतितमः सर्गः महोदर महापार्श्वौ हतौ दृष्ट्वा स रावणः तस्मिन् शनिहते वीरे विरूपाक्षे महाबले आविवेश महान् क्रोधो रावणं तु महामृधे सूतं संचोदयामास वाक्यं चेदमुवाचः निहतानाम् अमात्यानां रुद्धस्य नगरस्य च दुःखमेवापनेष्यामि हत्वा तौ रामलक्ष्मणौ रामवृक्षं रणे हन्मि सीतापुष्पफलप्रदं प्रशाखायस्य सुग्रीवो जाम्बवान् कुमुदो नलः द्विविदश्चैव मैन्दश्च अङ्गदोर् गन्धमादन हनुमांश सुषेणश्च सर्वे च हरियूतपाः सदिशो दशघोषेण रथस्यातिरथो महान् नादयन् प्रययौ तूर्णं राघवं चाभ्यधावत पूरिता तेन शब्देन सनदी गिरित्कानन संचचालमयी सर्व त्रस्तं सिंहमृगाद्विजां तामसं सुमहाघोरं चकारास्त्रं सुदारुणं निर्दहदाह कपीन् सर्वांस्ते प्रपेतुः समन्ततः उत्पपात रजो भूमौ तैर्भग्नैः संप्रदावितैः नहि तत्सहितुं शोकुर्ब्रह्मणा निर्मितं स्वयं तान्यनेकानि रावणस्य शरोत्तमैः दृष्ट्वा भग्नानि शतशो राघवः पर्यवस्थितः ततो राक्षसशार्दूलो दिव्राव्य विविद्राव्य हरिवाहिनीं सददर्श ततो रामं तिष्ठन् तमपराजितं लक्ष्मणेन सह भ्रात्रा विष्णुना वासवं यथा आलिखन् तमिवाकाशाम् अवष्टभ्य महद् धनुः पद्मपत्र विशालाक्षं दीर्घबाहुमरिन्दमम् ततो रामो महातेजा सौमित्रसहितो बली वानरां शरणे भग्नान् आपतन्तं च रावणं समीक्ष्य राघवो हृष्टो मध्ये जग्राहकार्मुकं विस्फारयितुमारेभे ततः स धनुरुत्तमं महावेगं महानादं निर्भिन्दनिव मोदिनीम् रावणस्य च रामविस्फारितेन च शब्देन राक्षसास्तेन पेतुश्च शतशस्तदा तयो शरपतं प्राप्य रावणो राजपुत्रयोः सबभौ च यथा राघुः समीपे शशिसूर्ययोः तमिच्छन् प्रथमं योद्धुं लक्ष्मणो निशितैः शरैः मुमोच धनुरायम्य शरानग्निशिखोपमान् तान्मुक्तमात्रनाकाशे लक्ष्मणेन धनुष्मता बाणान् बाणैर्मातेजा रावणः प्रत्यवारयत् एकमेकेन बाणेन त्रिभिस्त्रिन् दशभिर्दश लक्ष्मणश्च प्रतिच्छेद दर्शयन् पाणिलाघवम् अभ्यतिक्रम्य सौमित्रीं रावणः समितिञ्जय आससादरणे रामं स्थितं शैलमिवापरं स राघवं समासाद्य क्रोधसंरक्तलोचनः व्यसृजत् क्षरवर्षाणि रावणो राक्षसेश्वरः शरधारास्ततो रामो रावणस्य धनुश्चतुताः दृष्ट्वैवापतिता शीघ्रं बल्लाञ्जग्राह सत्वरं ताचरैर्गांस्ततो बल्लैस्तीक्ष्णैश्चिच्छेद राघवः दीप्यमानान् महाघोरान् शरानाशी विशोपमाम् राघवो रावणं तूर्णं रावणो राघवं तथा अन्योन्यं विविधैस्तीक्ष्णैः शरवर्षैर्ववर्षतुः
चेरतुश्चचिरं चित्रं मण्डलं सव्यदक्षिणं बाणवेगा सुमुक्षिप्ता वन्योन्यमपराजितो तयोर्भूतानि वित्रे सुरयुगपत् संप्रयुध्यतो युध्यतोः रौद्रयोः सायकं मुचोर्य यमांत कनिकाशयोः सततं विविधैर्व बाणैर् बभूव गगनं तदा गणैरिवातपापाये विद्युन्माला समाकुलैः गवाक्षितमिवाकाशं बभूव शर वृष्टिभिः महावेगै सुतीक्ष्णार्गै तीक्ष्णाग्रैः गृध्रपत्रैः सुवाचितैः शरान्धकारमाकाशं चक्रतुः प्रथमं तदा गतेस्तं तपने चापि महामेघाविवोस्थितौ तयोरभून्महायुद्धम् अन्योन्यवद काङ्क्षिणोः अनासाध्यमचिन्त्यं च वृत्रवासवयोरिव उभौ हि परमेश्वासौ उभौ युद्धविशारदौ उभावस्त्रविदां मुख्या उभौ युद्धे विविचेरतुः उभौ हि येन व्रजतस्ते येन तेन शरोर्मयः ऊर्मयो वायुना विद्धा जग्मुसागरयोरिव ततः संसक्तहस्तस्तु रावणो लोकरावणः नारा च मालां रामस्य ललाटे प्रत्यमुञ्चय रौद्रचाप प्रयुक्तां तां नीलोत्पलदलप्रभां शिरसाधारपद्रामो यद्रामो न व्यथामभ्यपद्यत अथ मन्त्रानपि जपन् रौद्रम् अस्त्रमुदीरयन् शरान् भूय समादाय रामक्रोधसमन्वितः मुमोच च महातेजा शापमास्यम्य वीर्यवान् तान् शरान् राक्षसेन्द्राय चिक्षेपाच्छिन्नमासायकः ते महामेघसङ्काशो कवचे पातिताः शराः अवध्ये राक्षसेन्द्रस्य न्यव्यतां जनयंस्तदा पुनरेवाततं रामो रतस्थं राक्षसाधिपं ललाटे परमास्त्रेण सर्वास्त्रकुशलोभिना ते भित्त्वा बाणरूपाणि पञ्चर्षीषा इवोरगाः श्वसन्तो विविशूर् भूमिं रावणप्रतिकूलिताः निहत्य राघवस्यास्त्रं रावणक्रोधमूर्छितः आसुरं सुमहाघोरम् अन्यदस्त्रं चकारसः सिंहव्याघ्रमुखांश्चापि खड्गकोकमुखानपि गृध्रश्चेणमुखांश्चापि शृगालवदनांस्तदा तथा ईहा मृगमुखाश्चापि व्याधितास्त्यान्तभयावहान् पञ्चास्याल्लोलिहानाश्च ससर्जनिशितान् शरान् करमुखांशान्यान् वराहमुखं संश्रितान् श्वानकुक्कुटवक्त्रांश मकराशी विशाननान् एतान् शान्यांश मायाभिः ससर्ज निशितान् शरान् रामं प्रति महातेजः क्रुद्धः सर्प इव श्वसन् आसुरेण समाविष्टः सोऽस्त्रेण रघुपुङ्गवः ससर्जास्त्रं महोत्साहं पावकं पावकोपमः अग्निदीप्तमुखान् बाणान् सत्र सूर्यमुखानपि चन्द्रार्धचन्द्रवस्वक्त्रांश धूमकेतुमुखानपि ग्रहनक्षत्रवर्णांश महोल्कामुखसंस्थितान्
विद्युद्विह्वोपमा शापि ससज्ज विविधान् शरान् ते रावणशरा घोरा राघवास्तस्त्र समाहताः विलयं जग्मुराकाशे जग्नुश्चैव सहस्रशः तदस्त्रं निहतं दृष्ट्वा रामेण क्लिष्टकर्मणा हृष्टा नेदुस्ततः सर्वे कपयः कामरूपिणः सुग्रीवाभिमुखा वीरा सम्परिक्षिप्य राघवम् ततस्तदस्त्रं विनिहत्य राघवः प्रसह्य तद्रावण हनिस्रुतं तद्रावण बाहुनिस्रुतं मुदान्वितो दाशरथिर्महात्मो महात्मा निवे विनेदुरुच्चैर्मुदिता कपीश्वरा ततस्तदस्त्रं विनिहत्य राघवः प्रसह्य तद्रावण बाहुनिस्तृतं मुदान्वितो दाशरथिर्महात्मा विनेदुरुच्चैर्मुदिता कपीश्वरा इत्याशे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये युद्धकाण्डे एकोनशततमः सर्गः।